अथ अष्टाविंशः सर्गः। प्रतिगृह्य ततोऽस्त्राणि प्रहृष्टवदनशुचिः गच्छन्नेव च काकुत्स्थो विश्वामित्रमथाब्रवीत्। गृहीतास्त्रोऽस्मि भगवन् दुराधर्षसुरैरपि अस्त्राणां त्वहमिच्छामि संहारं मुनिपुङ्गव। एवं ब्रुवति काकुत्स्थे विश्वामित्रो महामुनिः संहारं व्याजहाराथ धृतिमान् सुव्रतः शुचिः। सत्यवन्तं सत्यकीर्तिं धृष्टं रभसमेव च प्रतिहारतरं नाम पराङ्मुखमवाङ्मुखम्। लक्षाक्षविषमौ चैव दृढनाभसुनाभकौ दशाक्षशतवक्त्रौ च दशशीर्षशतोदरौ। पद्मनाभमहानाभौ दुन्दुनाभसुनाभकौ ज्योतिषं कृशनं चैव नैराश्य विमलावुभौ। यौ गन्धर्वहरिद्रौ च दैत्यप्रशमनौ तथा सार्चिर्माली धृतिर्माली वृत्तिमान् रुचिरस्तथा। पितृसौमनसं चैव विधूतमकरावुभौ करवीरकरं चैव धनधान्यौ च राघव। कामरूपं कामरुचिं मोहमावरणं तथा जृम्भकं सर्वनाभं च
संतानवर्णौ तथा। भृशाश्वतनयान् रामा भास्वरान् कामरूपिणः प्रतीक्ष मम भद्रन्ते पात्रभूतोऽसि राघव बाढमित्येव काकुत्स्थः प्रहृष्टेनान्तरात्मना। दिव्यभास्वरदेहाश्च मूर्तिमन्तः सुखप्रदाः केचिदङ्गारसदृशाः केचिद्धूमोपमास्तथा चन्द्रार्कसदृशाः केचित् प्रह्वाञ्जलिपुटास्तथा। रामं प्राञ्जलयो भूत्वा ब्रुवन् मधुरभाषिणः इमे स्म नरशार्दूल शाधि किं करवामते। मानसाः कार्यकालेषु साहाय्यं मे करिष्यथ गम्यतामिति तानाः यथेष्टं रघुनन्दनः। अथ ते राममामन्त्र्य कृत्वा चापि प्रदक्षिणम् एवमस्त्विति काकुत्स्थम् उक्त्वा जग्मुर्यथागतम्। स च तान् राघवो ज्ञात्वा विश्वामित्रं महामुनिं गच्छन्नेवाथ मधुरं श्लेक्ष्णं वचनमब्रवीत्। तन्मेघसङ्काशम् पर्वतस्या विदूरतः वृक्षशण्डमितो भाति परं कौतूहलं हि मे। दर्शनीयं मृगाकीर्णं मनोरममतीव च नानाप्रकारैश्चकुनैः वल्गुनादैरलङ्कृतम्। Thank you.
निःसृता स्म मुनिश्रेष्ठा कान्ताराद्रो महर्षणात् अनया त्ववगच्छामि देशस्य सुखवत्तया। सर्वं मेशं स भगवन् कस्याश्रमपदं त्विदम् संप्राप्ता यत्र ते पापाः ब्रह्मघ्ना दुष्टचारिणः। तव यज्ञस्य विघ्नाय दुरात्मानो महामुने भगवन्तस्य को देशः सा यत्र तव याज्ञिकी। रक्षितव्या क्रिया ब्रह्मन् मया वध्याश्च राक्षसाः एतत् सर्वं मुनिश्रेष्ठ श्रोतुमिच्छाम्यहं प्रभो। इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे अष्टाविंशः सर्गः।